पद्मावती देवी प्राची सन्ध्या प्रवर्तते। उत्तिष्ठ वरदे वन्द्ये श्रीवेङ्कटपतिप्रिये। पद्मे पद्मावती देवी प्राची सन्ध्या प्रवर्तते। उत्तिष्ठ वरदे वन्द्ये श्रीवेङ्कटपतिप्रिये। उत्तिष्ठोत्तिष्ठ हे पद्मे उत्तिष्ठ वरदेवते। उत्तिष्ठ हृदयाभिज्ञे श्रीनिवास रसालये। ब्रह्माण्ड भाण्ड वसते भवतापदूरे। ब्रह्मादिदैवत सुपूजित पाद पद्मे। श्री श्रीनिवास हृदयाम्बुज नित्य सत्ते। पद्मावती श्रुतियुते तव सुप्रभातम्। वृषशैलनाथ हृदयाब्ज मन्दिरे तव सुप्रभात सुमुहूर्त इन्दिरे। सुरकल्पवल्लि सुकवीन्द्र वन्दिते अलमेलुमङ्गमरमे मनोरमे। वृषशैलनाथ हृदयाब्ज मन्दिरे तव सुप्रभात सुमुहूर्त इन्दिरे। सुरकल्पवल्लि सुकवीन्द्र वन्दिते परमे रमे निरुपमे मनोरमे। श्रीवेङ्कटाचलपते सुकृतैकरङ्गे मङ्गापुरी मधुतरङ्ग कृपातरङ्गे। श्रीदेवि चिन्मय रसोज्ज्वल चित्रलीले पद्मावती श्रुतियुते तव सुप्रभातम्। ब्रह्माण्ड भाण्ड परिपूजित पाद पद्मे मङ्गापुरी वरसुधे वरदेवि पद्मे। लक्ष्मीपतेः प्रणय मन्दिर भाग्यरेखे पद्मावती श्रुतियुते तव सुप्रभातम्। ब्राह्मी मुहूर्त परिनर्तनशील सिक्तः फुल्लारविन्द मकरन्द रस प्रलिप्तः। मन्दानिलः सुललितः सुरभिः प्रवाति पद्मावती श्रुतियुते तव सुप्रभातम्। निद्रां विहाय निखिल द्विज दिव्य वृन्दः कल्याण गीत कलकूजित मातनोति। मङ्गापुरी विलसिते मधुर प्रभावे पद्मावती श्रुतियुते तव सुप्रभातम्। सङ्गीत शास्त्र सरसामृत सार पूर्णाः साहित्य तत्त्व नवनीत नवीन वर्णाः। मङ्गाम्बते सुमधुरं चरितं स्तुवन्ति पद्मावती श्रुतियुते तव सुप्रभातम्। नीलाञ्जनोज्ज्वल निरायत नीरजाक्षि पद्मप्रभा परम वैभव भव्य गात्री। भृङ्गाश्च मङ्गलरवैर्भवतीं भजन्ते पद्मावती श्रुतियुते तव सुप्रभातम्। माङ्गल्य शृङ्ग हृदयङ्गमदेवते श्रीः सौभाग्य कामित पराश्च नमन्ति नार्यः। सम्पूजयन्ति च समाहृत वस्तु जातैः पद्मावती श्रुतियुते तव सुप्रभातम्। देदीप्यमान करुणारस दिव्यमूर्ते विश्वैकरक्षण विशेषित विश्वकीर्ते। कल्याण निर्मल गुणोज्ज्वल सौम्य शक्ते पद्मावती श्रुतियुते तव सुप्रभातम्। क्षीराम्बुधि प्रिय सुते हरिचित्त सक्ते लावण्य राग रस रञ्जित रम्य वर्णे। हे आदिलक्ष्मि हित सन्तति दानशीले पद्मावती श्रुतिहिते तव सुप्रभातम्। पुण्यप्रपूर्ण पुरुषोत्तम पौर्णमासी दाक्षिण्यलिप्त करुणामृत जीवधात्री। हे धान्यलक्ष्मि जनजीवन सन्निधात्री पद्मावति श्रुतिहिते तव सुप्रभातम्। संसारमग्न शरणागत भक्त नौके सद्धर्म सत्य रथ संश्रित सत्पताके। हे धैर्य लक्ष्मि भय संचय नाश शक्ते पद्मावति श्रुतिहिते तव सुप्रभातम्। देवेन्द्र सन्नुत महाद्भुत शक्तियुक्ते साम्राज्यदान गुणरञ्जित सत्य शक्ते कर्म प्रमर्दिनि रमे गजलक्ष्मि देवी पद्मावति श्रुतिहिते तव सुप्रभातम्। सर्व प्रपञ्च समभाव समृद्धि मूले सत्पुत्र पौत्र वर सन्तति दानशीले सन्तान लक्ष्मि सुख सन्तति शान्ति लोले पद्मावति श्रुतिहिते तव सुप्रभातम्। विष्णोः सदा विजय वैभव विश्वरूपे दासानुदास परिपालन धर्म दीक्षे विश्वात्मिके विजयलक्ष्मि विनूत्न शक्ते पद्मावति श्रुतिहिते तव सुप्रभातम्। नानाविधार्थ चय दीपक शब्दमूले बुद्धिप्रदे भुवन मोहन सूक्तिशीले विद्याख्य लक्ष्मि विबुधेन्द्र विवर्धने श्रीः पद्मावति श्रुतिहिते तव सुप्रभातम्। विश्वैकगम्य विभवामृत रम्य रागे सम्पत्प्रदायिनि रमे हरिभाग्यरेखे दाक्षिण्यगात्रि धनलक्ष्मि दयार्द्रनेत्रे पद्मावति श्रुतिहिते तव सुप्रभातम्। नित्यं हि निग्रह कथा विमुखे विशुद्धे श्री स्वामि हृद्भृगुपदाहति रोषरूक्षे पुण्याकृते पुरुषकार पृथुस्वरूपे पद्मावति श्रुतिहिते तव सुप्रभातम्। पद्मेषु काख्यपुर पद्म सरोवराब्धेः श्री पञ्चमी शुभदिने महिते प्रभूते श्री विष्णुदान गुणवर्धन भव्य भाग्ये पद्मावति श्रुतिहिते तव सुप्रभातम्। श्री वेङ्कटेश हृदये कृतयोग निद्रे पद्मे स्तुवन्ति पदभक्तवराश्च भद्रे वाञ्छन्ति ते पुरुषकार कृपा कटाक्षम् पद्मावति श्रुतिहिते तव सुप्रभातम्। श्री श्रीनिवास हृदयङ्गम सङ्गमेषु प्रत्यक्ष साक्षिषु सुपुष्पित पङ्कजेषु मङ्गापुरे हरियुते त्यज योग निद्राम् पद्मावति श्रुतिहिते तव सुप्रभातम्। श्री वेङ्कटेश परिरम्भ सुखं विहाय मातः प्रबुध्य च हरिं मधुरं प्रबोध्य पाहि श्रियः पतियुते श्रित भक्त वृन्दम् पद्मावति श्रुतिहिते तव सुप्रभातम्। दारिद्र्य दुःख विनिवारिणि धर्मरक्ते सन्तोष सागर कृपामृत नित्य सिक्ते मङ्गापुरी जनहिते मधुसूदन श्रीः पद्मावती श्रुतियुते तव सुप्रभातम्। आकाशराजधरणी प्रियपुत्री लक्ष्मी। पद्मोद्भवे परमवैभवभूषिताङ्गी श्रीवेङ्कटेश हृदयेश्वरि विश्ववन्द्ये पद्मावती श्रुतियुते तव सुप्रभातम्। सम्भिन्न रम्य सरसीरुह साम्य वर्ण पादोज्ज्वले परम पावन कान्ति पूर्णे कारुण्य राग रस रञ्जित कामितार्थे। ಇದು ಹೀರೋ ಹೀರೋಯಿನ್ ಕತೆ ಅಲ್ಲ, ಇದು ಅಯ್ಯನ್ ಮನೆ ಕತೆ. ಆರತಿ ಚೆಲ್ಲೋದಕ್ಕಿಂತ ಮುಂಚೆ ಗಂಡ ಹೆಂಡತಿ ಹೆಸರು ಹೇಳಬೇಕು. ಜಾಜಿ. ಮಾವಯ್ಯನ ಸಾವಿಗೆ ನಿಮ್ ಹೆಂಡತಿ ಬರ್ಲಿಲ್ವಾ? ಪದ್ಮಾವತಿ ಶ್ರುತಿಯುತೆ ತವ ಸುಪ್ರಭಾತಂ. ಚಂದ್ರಾನನೆ ಮಧುರ ಸಾಮೃತ ಮಂದಹಾಸೆ ನೀಲೋತ್ಪಲೋಪಮ ಸುಲೋಚನ ಸೌಮ್ಯ ದೃಷ್ಟೇ ಸುಭ್ರೂಲತೆ ತಿಲಕ ಪುಷ್ಪ ಸುನಾಸಿಕೆ ಶ್ರೀಃ ಪದ್ಮಾವತಿ ಶ್ರುತಿಯುತೆ ತವ ಸುಪ್ರಭಾತಂ. ಶ್ರೀಲಕ್ಷ್ಮಿ ಹೇ ಮುಕುರ ಮುಗ್ಧ ಕಪೋಲ ಯುಗ್ಮೇ ಕರ್ಪೂರ ಕಾಂತಿ ವರದಾಡಿಮ ಬೀಜದಂತೆ ಬಿಂಬಾಧರೆ ಸುರಸನೆ ಮಧುಮಾಸಹಾಸೆ ಪದ್ಮಾವತಿ ಶ್ರುತಿಯುತೆ ತವ ಸುಪ್ರಭಾತಂ. ನೀರಂಧ್ರ ಕುಂತಲ ವಿನಿರ್ಮಲ ನೀಲವೇಣಿ ಸದ್ರತ್ನ ಪೀಠ ಸಮವರ್ಣ ಲಲಾಟ ಕಾಂತೆ ಆಪನ್ನ ದೀನ ರವ ಸಂಶ್ರವಣಾಪ್ತ ಕರ್ಣೆ ಪದ್ಮಾವತಿ ಶ್ರುತಿಯುತೆ ತವ ಸುಪ್ರಭಾತಂ. ಶ್ರೀರಂಗನಾಯಕಿ ಕೃಪಾರಸಭೂಷಿತಾಂಗಿ ನಿತ್ಯಾನಪಾಯಿನಿ ಹರೇರ್ಹೃದಯಾಬ್ಜಭೃಂಗಿ ಕಲ್ಯಾಣ ಲಕ್ಷಣ ವಿಲಕ್ಷಣ ಕಲ್ಪವಲ್ಲಿ ಪದ್ಮಾವತಿ ಶ್ರುತಿಯುತೆ ತವ ಸುಪ್ರಭಾತಂ. ಸೂರ್ಯೋದಯೇ ಸರಸಿಜೇಷು ರುಚಿಃ ಪ್ರಭೂತಾ ಶ್ರೀಲಕ್ಷ್ಮಿ ಸೇವನ ಪರಾಸ್ತವ ಭಕ್ತಿ ಪೂತಾಃ ಸಂಧ್ಯಾ ಕೃತೇ ಶುಕಪುರೀ ತ್ರಿದಶೇಂದ್ರ ವಂದ್ಯೇ ಪದ್ಮಾವತಿ ಶ್ರುತಿಯುತೆ ತವ ಸುಪ್ರಭಾತಂ. ಪದ್ಮಾವತಿ ಪರಮವೈಭವ ಸುಪ್ರಭಾತಂ. ಪ್ರಾಚಾರ್ಯವರ್ಯ ಸುಹಿತಂ ಪರಮಂ ಪ್ರಪೂತಂ ಶ್ರೀವೇಂಕಟೇಶ ಪುಲಕಾಂಕಿತ ಪುಣ್ಯಜಾತಂ ಶ್ರೀವೈಷ್ಣವಾದೃತ ಮನೋರಥ ಮಂತ್ರಗೀತಂ ಮಂಗಾಪುರಿ ಪರಮದೈವತ ಸತ್ವರಮ್ಯಂ ಶ್ರೋತ್ರೇಂದ್ರಿಯೋತ್ಸವಮಯಂ ವಿಬುಧೇಂದ್ರ ವಂದ್ಯಂ ಪದ್ಮಾವತಿ ಸಹಿತ ವೆಂಕಟನಾಥ ಚಿತ್ರಂ ಸಂಸಾರತಾಪ ಪರಿತಪ್ತ ಜನಾತಪತ್ರಂ ಶ್ರೀವತ್ಸ ಚಿಹ್ನ ಸುತ ಭಟ್ಟರು ಯುಗ್ಮ ವೇದ ವ್ಯಾಸಾಖ್ಯ ರಂಗ ಇತಿ ಭಟ್ಟರು ಸಂಪ್ರಣೀತಂ ಪದ್ಮಾವತಿ ಶ್ರುತಿಯುತಂ ಹಿ ಹರಿಪ್ರಿಯಾ ಸುಗೀತಂ ಸುವಿಶ್ವಸುಖಿತಂ ಶುಭ ಸುಪ್ರಭಾತಂ ಶ್ರೀವತ್ಸ ಚಿಹ್ನ ಸುತ ಭಟ್ಟರು ಯುಗ್ಮ ವೇದ ವ್ಯಾಸಾಖ್ಯ ರಂಗ ಇತಿ ಭಟ್ಟರು ಸಂಪ್ರಣೀತಂ ಪದ್ಮಾವತಿ ಶ್ರುತಿಯುತಂ ಹಿ ಹರಿಪ್ರಿಯಾ ಸುಗೀತಂ ಸುವಿಶ್ವಸುಹಿತಂ ಶುಭ ಸುಪ್ರಭಾತಂ. ಮಧುಸೂದನ ಮಾನಸ ವಾಸರತೆ ಭವರೋಗ ನಿವಾರಿಣಿ ಭಕ್ತಹಿತೆ ಕರುಣಾರಸವಾಹಿನಿ ಕಲ್ಪಲತೆ ಪರಿಪಾಹಿ ಸದಾ ಪರಮಾರ್ಥಯುತೆ. मधुसूदन मानस वासरते भवरोग निवारिणि भक्तहिते। करुणारसवाहिनि कल्पलते परिपाहि सदा परमार्थयुते। सकलामर सन्नुत सत्त्वयुते शरणागत पालन सत्यरते। शुकपट्टणवास विशिष्टमते पुरुषार्थकृते भुवनार्थवृते। वरलक्ष्मि सुरप्रमुखोल्लिखिते स्वर राग सुधारस पल्लविते। प्रकृते विकृते सुकृते ललिते विधितप्तहिते विबुधेन्द्रनुते। पुरुषोत्तम पुण्य फलोल्लसिते वसुधैक वदान्य गुणोज्ज्वलिते। श्रितलोक दयामय दृष्टिरते भवबन्ध विमोचन युक्तियुते। शरदिन्दु समानल सद्वदने सुमवृन्द सुगन्ध सुधा सदने। अति पावन जीवन गानरते हरिचन्दन चर्चित हेमलते। वरमङ्गल रङ्ग तरङ्ग सुधा हृदयङ्गम सङ्गम रागरसे। वसुधारिणि रोग निवारिणि हे हरिचित्त विहारिणि पाहि रमे। निरुपाधिक नित्य कृपा कलिते शरणागत रक्षण सल्ललिते। विबुधोत्तम विष्णु मनोलसिते कमनीय कलामय काव्य कथे। कमले विमले कलिकल्पलते कमलासन शङ्कर शक्रनुते। वरदे विरमे वरये कलये वरवेङ्कटनायक हृन्निलये। सदा सत्यसन्धे चिदानन्द हृद्ये प्रशान्ते त्रिसन्ध्ये रमे विश्ववन्द्ये। अहो श्रीनिवास प्रिये सत्यमाये महालक्ष्मि नित्यं भजे देवि पद्मे। हरेर्दानशील प्रवृद्धि प्रसिद्धे रमे भावये रम्यलीला विलासे। सुरेन्द्रार्चिते चन्द्र सौम्ये वदान्ये प्रकृष्टे प्रशान्ते सदा पाहि पद्मे। मङ्गापुरी महालक्ष्मी महैश्वर्य प्रदे स्वधे। त्रिकालज्ञे सदाभिज्ञे रक्ष रक्ष हरिप्रिये। मङ्गापुरी महालक्ष्मी महैश्वर्य प्रदे स्वधे। त्रिकालज्ञे सदाभिज्ञे रक्ष हरिप्रिये। श्रीकुन्तायुध निर्मिते हि हरिणा पद्माभिधे पुष्करे। श्रीमद्वादश वर्ष निश्चल तपस्वर्णाम्बुजाराधिते। पञ्चम्यां शुभ कार्तिके भृगुदिने श्रीशुक्लपक्षे हरे साक्षात्कारमुपागते भगवति श्रीदेवि पद्मे भजे। श्रीकुन्तायुध निर्मिते हि हरिणा पद्माभिधे पुष्करे। श्रीमद्वादश वर्ष निश्चल तपस्वर्णाम्बुजाराधिते। पञ्चम्यां शुभ कार्तिके भृगुदिने श्रीशुक्लपक्षे हरे साक्षात्कारमुपागते भगवति श्रीदेवि पद्मे भजे। हे पद्मे हरिवल्लभे श्रुतिनुते कारुण्य भावाकृते। सौम्ये वेङ्कटनाथ चित्त सदने सम्पूर्ण चन्द्रानने। ब्रह्मेन्द्रादि सुभक्त वृन्द विनुते ब्रह्माण्ड भाण्डादृते। श्रीमङ्गापुर देवते श्रितहिते मां पाहि पद्मालये। हे पद्मे हरिवल्लभे श्रुतिनुते कारुण्य भावाकृते। सौम्ये वेङ्कटनाथ चित्तसदने सम्पूर्णचन्द्रानने ब्रह्मेन्द्रादिसुभक्तवृन्दविनुते ब्रह्माण्ड भाण्डादृते श्रीमङ्गापुरदेवते श्रितहिते मां पाहि पद्मालये। पद्मोपमौ वरगुणौ करुणान्तरङ्ग गङ्गातरङ्ग हृदयङ्गमकान्तिपूरौ प्रेमाकरौ परमपावन भाग्यहारौ पद्मावती सुचरणौ शरणं प्रपद्ये। मञ्जीररत्न रुचिरञ्जित मञ्जुवर्णौ मन्दार पल्लव समौ महनीय मान्यौ भव्यौ भवाब्धितरणौ वरदौ प्रकृष्टौ पद्मावती सुचरणौ शरणं प्रपद्ये। हृद्यौ सुगन्ध सुकुमार गुण प्रपूर्णौ सौवर्ण सद्मनव पद्म समान वर्णौ मङ्गापुरी विकरणोज्ज्वल रत्नदीपौ पद्मावती सुचरणौ शरणं प्रपद्ये। श्री वेङ्कटेश हृदयाब्ज विशेष रक्तौ श्री श्रीनिवास परतत्त्व विनूत्न वेदौ वेदान्त वेद्य विभुवैभव भूषितौ द्वौ पद्मावती सुचरणौ शरणं प्रपद्ये। सप्ताद्रिनाथ सरसीरुह नेत्र युग्म सन्तोष सन्तति विवर्धन रम्यशीलौ सत्य प्रपञ्चित चराचर विश्ववन्द्यौ पद्मावती सुचरणौ शरणं प्रपद्ये। वाचामगोचर महाविभवाभिरामौ वात्सल्य नाम वरसद्गुणवाञ्छितार्थौ आनन्द सागर सुधारस पूर्ण पद्मौ पद्मावती सुचरणौ शरणं प्रपद्ये। भक्ति प्रदीप्त वर भक्त नुति प्रवृद्धौ सर्वार्थदान चतुरौ हि जगत् प्रसिद्धौ पुण्य प्रपूर्ण भुवनोत्सव नाट्य वेदौ पद्मावती सुचरणौ शरणं प्रपद्ये। सन्ध्यात्रये सकल लोक महाप्रकाशौ कल्याण शृङ्ग करुणामृत कल्पवृक्षौ लावण्य राग ललितौ ललना मनोज्ञौ पद्मावती सुचरणौ शरणं प्रपद्ये। वेदान्त शास्त्र विशदीकृत शक्ति सारौ सत्येतिहासदति सेवित सत्त्वहारौ सत्काव्य नाटक समाहित भावजीवौ पद्मावती सुचरणौ शरणं प्रपद्ये। भक्ति प्रपञ्च परिपालन बद्ध दीक्षौ भक्त प्रवक्तृ नव जीवन भाग्य मन्त्रौ चिन्ताहरौ चिरचिदीश्वर चिद्विलासौ पद्मावती सुचरणौ शरणं प्रपद्ये। श्री सुन्दरौ श्रित जनावन चित्रसारौ श्री वेङ्कटेश्वर मनोहर चित्तचोरौ सृष्टिस्थिति प्रलय सञ्चय पुण्यशीलौ पद्मावती सुचरणौ शरणं प्रपद्ये। पुष्प प्रपूर्ण सुषमावृत रम्य रूपौ विश्वासिनेत्र परिरञ्जित विश्वदीपौ सन्मन्त्र तन्त्र वरनूपुर भव्य भासौ पद्मावती सुचरणौ शरणं प्रपद्ये। विश्वासवर्धक विशेष गुण प्रकीर्णौ विश्वप्रकर्ष परिपोषक शक्ति पूर्णौ पुण्याकरौ भुवन मोहन मोहनौ द्वौ पद्मा। पद्मावती सुचरणौ शरणं प्रपद्ये। मङ्गापुरी सतत सङ्गत चन्द्रहासौ संसारतापचय भञ्जक सद्विलासौ पद्मोज्ज्वलौ परतरौ मृदुलौ सुशीलौ पद्मावती सुचरणौ शरणं प्रपद्ये। श्रीलक्ष्मि चिन्तित फलामृत दानशीले श्रीवेङ्कटेश दयिते श्रित भक्तलोले मङ्गाम्बहे मधुर मङ्गल रम्य रङ्गे वागर्थ सिद्धि वरदे प्रणमामि पद्मे। श्रीलक्ष्मि चिन्तित फलामृत दानशीले श्रीवेङ्कटेश दयिते श्रित भक्तलोले मङ्गाम्बहे मधुर मङ्गल रम्य रङ्गे वागर्थ सिद्धि वरदे प्रणमामि पद्मे। श्रीरङ्गराज करुणामृत सत्प्रसाद श्रीकूरनाथ सुत भट्टरु वंश जातः श्रीरङ्ग भट्टरभितः पददास मध्ये पद्माम्ब पद्मचरणौ शरणं प्रपद्ये। श्रीरङ्गराज करुणामृत सत्प्रसाद श्रीकूरनाथ सुत भट्टरु वंश जातः श्रीरङ्ग भट्टरभितः पददास मध्ये पद्माम्ब पद्मचरणौ शरणं प्रपद्ये। रमे श्री वेङ्कटाद्रीश हृदये सदये सती पद्मावति महादेवी श्री महालक्ष्मि मङ्गलम्। रमे श्री वेङ्कटाद्रीश हृदये सदये सती पद्मावति महादेवी श्री महालक्ष्मि मङ्गलम्। कल्याण सद्गुणोद्धाम धामोद्भूत महाकृते इन्दिरे भक्ति सिन्दूरे श्री महालक्ष्मि मङ्गलम्। मङ्गापुरी महानन्द भक्ति साम्राज्य देवते सुधागम्ये सदा रम्ये श्री महालक्ष्मि मङ्गलम्। आपादमस्तकाक्रान्त भक्त वात्सल्य भूषणे अहो पद्मावती देवी श्री महालक्ष्मि मङ्गलम्। सद्भक्त भक्ति सङ्गीत साहित्यामृत सङ्गमे रमे वाग्देवते नित्यं श्री महालक्ष्मि मङ्गलम्। महाभाग्ययुते मन्त्रपूजिते माधव प्रिये वरगात्रि महाधात्री श्री महालक्ष्मि मङ्गलम्। अनन्ते संस्कृते विश्वविख्यात विमलाकृते अचिन्त्ये श्रुति सौन्दर्ये श्री महालक्ष्मि मङ्गलम्। ब्रह्माण्ड भाण्ड सम्पूर्ण वैभवे विभु सम्भवे अनन्त हृदयानन्दे श्री महालक्ष्मि मङ्गलम्। कृपारस महोत्तुङ्गे स्वर्गङ्गे सर्वमङ्गले वदान्ये भार्गवी मातः श्री महालक्ष्मि मङ्गलम्। प्रसन्ने पद्मसम्भूते भूषणानां विभूषणी प्रशान्ते नित्य सौभाग्ये श्री महालक्ष्मि मङ्गलम्। ऐश्वर्य विग्रहे विद्ये नित्यमज्ञात निग्रहे श्री वेङ्कटपति प्राणे श्री महालक्ष्मि मङ्गलम्। शान्तामृत रसस्वान्ते सर्वलोक सुखप्रदे सर्वार्ति शमने सौम्ये श्री महालक्ष्मि मङ्गलम्। मङ्गाम्ब महिते भृत्य बृन्दारक सुसेविते मङ्गापुर महोल्लासे श्री महालक्ष्मि मङ्गलम्। श्रीरामानुज चैतन्ये श्रीवैष्णव समर्चिते श्रीयागदेवते पद्मे श्रीमहालक्ष्मि मङ्गलम् श्रीनिवास प्रिय कथे चिदानन्द रसात्मिके माङ्गल्य गङ्गे मङ्गाख्ये श्रीमहालक्ष्मि मङ्गलम् श्रीनिवास प्रिय कथे चिदानन्द रसात्मिके माङ्गल्य गङ्गे मङ्गाख्ये श्रीमहालक्ष्मि मङ्गलम् मङ्गलाशासन पराः मदाचार्य पुरोगमाः पूर्वाचार्याः प्रगायन्ति श्रीमहालक्ष्मि मङ्गलम् मङ्गलाशासन पराः मदाचार्य पुरोगमाः पूर्वाचार्याः प्रगायन्ति श्रीमहालक्ष्मि मङ्गलम्। పద్మావతి మది దోచిన శ్రీనివాసుడు, పద్మావతి మది దోచిన శ్రీనివాసుడు, భక్తావన దీక్షారత చిద్విలాసుడు, చిద్విలాసుడు, శ్రీనివాస మనోరాజ్య నాయికయగు పద్మ, జ్ఞాన భక్తి భరిత సుగుణ వరమణి గణ సద్మ, శ్రీనివాస మనోరాజ్య నాయికయగు పద్మ, జ్ఞాన భక్తి భరిత సుగుణ వరమణి గణ సద్మ, వరమణి గణ సద్మ. పద్మావతి మది దోచిన శ్రీనివాసుడు, పద్మావతి మది దోచిన శ్రీనివాసుడు. ఈ ఇరువురి దాంపత్యము విశ్వానికి శుభకరము, ఈ ఇరువురి వాత్సల్యము భక్తాళికి హితకరము. ఈ ఇరువురి దాంపత్యము విశ్వానికి శుభకరము, ఈ ఇరువురి వాత్సల్యము భక్తాళికి హితకరము, భక్తాళికి హితకరము. పద్మావతి మది దోచిన శ్రీనివాసుడు, పద్మావతి మది దోచిన శ్రీనివాసుడు. శీలవతి వేదవతి దాల్చిన మహదవతారం, శ్రీవరసతి పద్మావతి శ్రీనివాస గళహారం. శీలవతి వేదవతి దాల్చిన మహదవతారం, శ్రీవరసతి పద్మావతి శ్రీనివాస గళహారం, శ్రీనివాస గళహారం. పద్మావతి మది దోచిన శ్రీనివాసుడు, పద్మావతి మది దోచిన శ్రీనివాసుడు. Thank you. దివ్యమూర్తి తాదాత్మ్యం ప్రకృతి పురుష నిత్య కళ్యాణాద్భుత మహాత్మ్యం. పద్మా శ్రీనివాస దివ్యమూర్తి తాదాత్మ్యం ప్రకృతి పురుష నిత్య కళ్యాణాద్భుత మహాత్మ్యం ప్రకృతి పురుష నిత్య కళ్యాణాద్భుత మహాత్మ్యం. పద్మావతి మది దోచిన శ్రీనివాసుడు భక్తావన దీక్షారత చిద్విలాసుడు చిద్విలాసుడు. పద్మావతి మది దోచిన శ్రీనివాసుడు శ్రీనివాసుడు శ్రీనివాసుడు.